ಶ್ರೀ ಗುರುಭ್ಯೋ ನಮಃ. ಹರಿ ಓಂ. ಶ್ರೀ ಗಣೇಶಾಯ ನಮಃ. ಶ್ರೀಮಾತ್ರೇ ನಮಃ. ಓಂ ಕಾಮೇಶ್ವರ ತಪಸ್ಸಿದ್ಧೈ ನಮಃ. ஸ்ரீமத் பாகவத மகாபுராண மூல பாராயணம் ஸ்கந்தம் 1 அத்தியாயம் 18. ஓம் நமச்சண்டிகாயை சூதவாச்ச ஸ்ருத்வா தம் ஆகதம் ராஜா மந்திரிபிः சகித शुचिः पुरपुरोहितं कृत्वा गुरुपुत्रं समभ्यगात् कृत्वार्हणं नृपः सम्यक् तत्तासनमनुत्तमं पप्रच्छ कुशलं गां च विनिवेद्य पयस्विनीं स च तां नृपपूजां वै प्रत्यगृह्णाद्यथाविधि पप्रच्छ कुशलं राज्ञे स्वं निवेद्य निरामयं कृत्वा कुशलसम्प्रश्नम् उपविष्टं सुखासने सुखं व्याससुतं शान्तं पर्यपृच्छत पार्थिवः. किं निमित्तं महाभाग निःस्पृहस्य च मां प्रति जातं ह्य आगमनं ब्रूहि कार्यं तन्मुनिसत्तम. शुक उवाच व्यासेनोक्तमहाराज कुरुतार परिग्रहं सर्वेषाम् आश्रमाणां च गृहस्थाश्रम उत्तमः मया नाङ्गीकृतं वाक्यं मत्वा बन्धं गुरोरपि न बन्धोऽस्तीति तेनोक्तो नाहं तत्कृतवान् पुनः इति सन्दिग्धमनसं मत्वा स मुनिसत्तमः उवाच वचनं तथ्यं मिथिलां गच्छमाशोचः राज्योऽस्ति जनकस्तत्र जीवन्मुक्तो नराधिपः विदेहो लोकविदितः पाति राज्यमकण्टकं कुर्वन् राज्यं तथा राजा मायापाशैर्न पद्यते. पश्यतं नृपशार्दूलं त्यज मोहं मनोगतं कुरुतारान् महाभाग पृच्छवा भूपतिं च तं सन्देहं ते मनोजातं कथयिष्यति पार्थिवः. तच्छ्रुत्वा वचनं तस्य मामेहि तरसा सुत सम्प्राप्तोऽहं महाराज त्वत्पुरेश तदाज्ञया मोक्षकामोऽस्मि राजेन्द्र ब्रूहि कृत्यं ममानग तपस्तीर्थव्रजेष्याश्च स्वाध्यायतीर्थसेवनं ज्ञानं वा वद राजेन्द्र मोक्षं प्रति च कारणं. जनक उवाच शृणु विप्रेण कर्तव्यं मोक्षमार्गश्रितेन यत् उपनीतो वसेदादौ वेदाभ्यासाय वै गुरौ अधीत्य वेद न्यायवृत्तिस्तु सन्तोषी निराशी गतकल्मषः अग्निहोत्रादिकर्माणि कुर्वाणः सत्यवाक्शुचिः पुत्रं पौत्रं समासाद्य वानप्रस्थाश्रमे वसेत् तपसा षड्रिपूञ्जित्वा भार्यां पुत्रे निवेश च सर्वानग्निन्यतान्यायम् आत्मन्यारोप्य धर्मवित् वसेत् तुर्याश्रमे श्रान्तः शुद्धे वैराग्यसम्भवे विरक्तस्याधिकारोऽस्ति सन्यासे नान्यथा क्वचित् वेदवाक्यमिदं तथ्यं नान्यतेति मतिर्मम. सुखाष्टाचत्वारिंशद्वै संस्कारा वेदबोधिता 40 गृहस्थ शुक उवाच उत्पन्ने हृदि वैराग्ये ज्ञानविज्ञानसम्भवे अवश्यमेव वस्तव्याम् आश्रमेषु वनेषु वा. जनक उवाच इन्द्रियाणि बलिष्ठानि न नियुक्तानि मानद अपक्वस्य प्रकुर्वन्ति विकारां स्थाननेकषः भोजनेच्छां सुखेच्छां च शय्येच्छामात्मजस्य च यदि भूत्वा गतं कुर्याद् विकारे समुपस्थिते दुर्जरं वासनाजालं न शान्तिमुपयाति वै. अतस्तच्च मनार्थाय क्रमेण च परित्यजेत् ऊर्ध्वं सुप्तपदद्येव न शयानपदद्यतः परिव्रज्य परिभ्रष्टो न मार्गं लभते पुनः. यथा पिपीलिका मूला चाकायामधिरोहति शनैः शनैः फलं याति सुखेन पदगां कामिनी विहङ्गस्तरसा याति विघ्नशङ्गामुदस्व वै. श्रान्तो भवति विश्रम्य शुकं याति पिपीलिका मनस्तु प्रबलं काममजेयमक्तात्मभिः अथ क्रमेण जेतव्यम् आश्रमानुक्रमेण च गृहस्थाश्रमसंस्थोऽपि शान्त सुमतिरात्मवान् न च
हृष्येन्न च तपेल् लाभालाभे समोद्भवेत् विगतं कर्म कुर्वाणः त्यजं चिन्तान् व्यचवितं च यत् आत्मलाभेन सन्तुष्टो मुच्यते नात्र संशयः पश्याहं राज्यसंस्थोऽपि जीवन्मुक्तो यथा नगत् विचरामि यथा कामं न मे किञ्चित् प्रजायते भुञ्जानो विविधान् भोगान् कुर्वन् कार्याण्यनेकशः भविष्यामि यथाहं त्वं तथा मुक्तो भवानघ कथ्यते खलु यदृश्यम् अदृश्यं बध्यते कुतः दृश्यानि पञ्चभूतानि गुणा तेषां तथा पुनः आत्मा कम्योनुमानेन प्रत्यक्षो न कदाचन स कथं बध्यते ब्रह्माग्निः विकारो निरञ्जनः मनस्तु सुखदुःखानां महतां कारणं द्विज जाते तु निर्मले ह्यस्मिन् सर्वं भवति निर्मलं भ्रमन् सर्वेषु तीर्थ न देहो न च जीवात्मा न इन्द्रियाणि परन्तप मन एव मनुष्याणां कारणं बन्धमोक्षयोः शुद्धो मुक्तः सदैवात्मा न वै बध्येत कर्हिचित् बन्धमोक्षौ मनस्संस्थौ तस्मिन् शान्ते प्रशाम्यति शत्रुर्मित्रमुदासीनो भेदा सर्वे मनोगताः एकात्मत्ये कथं भेदः सम्भवेद्वैतदर्शनात् जीवो ब्रह्म सदैवाहं नात्र कार्या विचारणा भेदबुद्धिस्तु संसारे वर्तमाना प्रवर्तते अविद्येयं महाभागविद्या चैतन्यवर्तनं विद्या विद्ये गुणागुणेषु वर्तन्ते भूतानि च तथैव च इन्द्रियाणि इन्द्रियार्थेषु को दोषस्तत्र चात्मनः मर्यादा सर्वरक्षार्थं कृता वेदेषु सर्वशः अन्यथा धर्मनाशः स्यात् सौगतानामिवानघ धर्मनाशो विनष्टः स्यात् वर्णाचारोति वर्तितः अतो वेदप्रतिष्ठेन मार्गेण गच्छतां शुभं शुक उवाच सन्देहो वर्तते राजन्न निवर्तते मे क्वचित् भवता गतितं यत्तत् शृण्वतो मे नराधिप वेदधर्मेषु हिंसा स्याद् अधर्म बहुला हि सा कथं मुक्तिप्रदो धर्म वेदोक्तो बत भूपते प्रत्यक्ष सौत्रामणौ तथा प्रोक्तः प्रत्यक्षेण सुराग्रहः द्यूतक्रीडा तथा प्रोक्ता व्रतानि विविधानि च श्रूयते स्म पुरा ह्यासी च बिन्दुर्नृपोत्तमः यज्वा धर्मपरो नित्यं वदान्यः सत्यसागरः गुप्ता च धर्मसेतूनां शास्ता चोत्पदगामिनां यज्ञाच्च विहिता तेन बहवो भूरिदक्षिणाः चर्मणां पर्वतो जातो विन्ध्याचलसमप्नः मेघां पुप्लावनाज्जाता नदी चर्मण्वती शुभा सोऽपि राजा दिवं यातः कीर्तिरस्याचला भुवि एवं धर्मेषु वेदेषु न मे बुद्धि प्रवर्तते स्त्रीसङ्गेन सदा भोगे जनक उवाच हिंसा यज्ञेषु प्रत्यक्षा सा हिंसा परिकीर्तिता उपाधियो गतो हिंसा नान्यतेति विनिर्णयः यथा चेन्दनसंयोगात् अग्नौ धूम प्रवर्तते तद्वियोगात् तथा तस्मिन् निर्धूमत्वं विभाति वै अहिंसां च तथा विद्धि वेदोक्तां मुनिसत्तम रागिणां सापि हिंसैव निःस्पृहाणां न सा मता अरागेण च यत्कर्म तदाहंकारवर्जितम् अकृतं वेद विद्वांसः प्रवदन्ति मनीषिणः
गृहस्थानां तु हिंसैव या यज्ञे द्विजसत्तम आरागेण च यत्कर्म तथाहंकारवर्जितं सांहिसैव महाभाग मुमुक्षूणां जितात्मनाम् इति श्रीमद्देवी भागवत महापुराणे अष्टादशसहस्रयां संहितायां प्रथमस्कन्धे शुकाय जनकोपदेशवर्णनं नाम अष्टादशोऽध्यायः। ॐ श्री जगदम्बार्पणमस्तु।